अथ द्वारशतो त्रे पञ्चमोऽध्यायः हरिः ओ वासुदेवापरिमे यासु धावन् सुन्दरि पान्दा धराधराधारण धरा अधिकबन्धं रन्धाय बोधा चिन्ते पिधारं बन्धोरा केशव केशा वा केशा माधव माधव साधक वन्दे बाधक बोधक शुद्ध क माधे गोविन्द गोविन्द पुरतारा वन्दे स्कन्दा जो दण्डारा वन्दे तादा विष्णो जिष्णोग्र धष्णो वि वन्दे कृष्ण सृष्टा वधिष्णो सु मधुसूदनदा नाम सादाना वन्दे दैवतमोदित मोदिता त्रिविक्रम पारा विक्रम निष्क्राम विक्रमा वन्दे सुक्राम संक्राम वक्रा वामाना वामाना भामाना वन्दे सामाना सीमाना शामाना सान श्रीधर श्रीधारा सन्धारा वन्दे धारा कन्धाराधारी ऋषिकेश सुकेशा पारेशा शा वि वन्दे शरणेश कलेशालेशा सुकेशात्माना पाशुबोद्भावा वन्दे सम्भ्रत लोका भारा भार भू ीर्थन्द्रकृता हे गीतेरयम् परमादरतः परलोकविलोकन सूर्यरि भारि भक्तिविवर्धन चौण्डतमा इति श्रीमदानन्दतीर्थ भगवत्पादाचार्य विरतितत्त्वादत्तोत्रे पञ्चमोऽध्यायः